नमो ॐ ज्येष्ठाय च कनिष्ठाय च नमो ज्येष्ठाय च कनिष्ठाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः पूर्वजाय च परजाय च नमः पूर्वजाय च परजाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो मध्यमाय चापगल्भाय च चापगल्भाय च चापगल्भाय च नमो मध्यमाय चापगल्भाय च नमो मध्यमाय चापगल्भाय च नमो मध्यमाय चापगल्भाय च नमो ॐ ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च चापगल्भाय च चापगल्भाय च चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमो जगन्याय च बुध्नियाय च बुध्नियाय च बुध्नियाय च नमो जगन्याय च बुध्नियाय च नमो जगन्याय च बुध्नियाय च नमो जगन्याय च बुध्नियाय च नमो ॐ ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमः सोऽभ्याय च सप्रतिसर्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमः
सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षीम्याय च नमो याम्याय च क्षीम्याय च नमो याम्याय च क्षीम्याय च नमो ॐ ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्वाय च नमो जघन्याय च बुद्नियाय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षीम्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः उर्वर्याय च उर्वर्याय च खल्याय च नमः उर्वर्याय च कल्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय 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 च नमो ॐ ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षीम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽव्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः
नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमो वन्याय च कक्ष्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः श्रवाय च प्रतिश्रवाय च श्रवाय च प्रति is flat च प्रति is flat नमः श्रवाय च प्रतिश्रवाय च नमः श्रवाय च प्रतिश्रवाय च नमः श्रवाय च प्रतिश्रवाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः सोऽभ्याय च प्रति सर्याय च नमो याम्याय च क्षीम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमः वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च. When you say Namah Shlokya, Namah Shulanga, and similarly Namah Sobhya, just put the half sir to that. Okay, Namah Sobhya. Yeah. One more time, please. नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च. नमः आशुषेणाय चाशुरथाय च नमः आशुषेणाय नमः आशुषेणाय चाशुरथाय च नमः आशुषेणाय चाशुरताय च. only चानदर्थम, okay? नमः आशुषेणाय चाशुरथाय च नमः आशुषेणाय चाशुरताय च. You will pause after here, then cha will go down. Nama Ashushenaya Chashurathaya Cha. Nama Ashushenaya Chashurathaya Cha. Nama Ashushenaya Chashurathaya Cha. Namo Om Jeshthaya Cha Kanishthaya Cha Nama Purvajaya Cha Parajaya Cha Namo Madhyamaya Cha Galvaya Cha Namo Jaganyaya Cha Buddhiyaya Cha Namah Sobhyaya Cha Pradisarjaya Cha Namo Yamyaya Cha Kshimyaya Cha Nama Urvaryaya Cha
खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च श्रवाय च नमः आशुषेणाय चाशुरथाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुध्नियाय च नमः शोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय च आवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च. Just two things that Namah Sobhyaya, that will give half sir there. Namah Sobhyaya. And Namah Shlokyaya, that part, just concentrate on that, okay? Namah Shuraya Chavabindhate Cha. Namah Shuraya. Namah Shuraya Chavabindhate Cha. Namah Shuraya Chavabindhate Cha. Chavabindhate Cha. Namah Shuraya Chavabindhate Cha. Namah Shuraya Chavabindhate Cha. Namah Shuraya Chavabindhate Cha. Namah Shuraya. Mardartham, no? Why not going down? Namah Shuraya Chavabindhate Cha. Namah Shuraya Chavabindhate Cha. Chavabindhate Cha. Okay, one more time. Namah Shuraya Chavabindhate Cha. Good. Namah Shuraya Chavabindhate Cha. Namo Varmine Cha Varuthine Cha. Namo Varmine Cha Varutine Cha. Namo Varmine Cha Varutine Cha. Namo Om Jyeshtaya Cha Kanishthaya Cha Namah Purvajaya Cha Parajaya Cha Namo Madhyamaya Cha Galvaya Ganyaya Cha Budniyaya Cha Namah Sombhyaya Cha Saryaya Cha Namo Yamyaya Cha Kshimyaya Cha Namah Urvaryaya Cha Khalyaya Cha Namah Shlokyaya Chavasanyaya Cha Namo Vanyaya Cha Kakshyaya Cha Namah Shravaya Cha Pradishravaya Cha Namah Ashushenaya Chashurathaya Cha Namah Shuraya Chavabindhate Cha. Namo Varmine Cha Varuthine Cha.
नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूतिने च. Some few mistakes. Namah Shuraya and Chashurathaya. Only ra suritam. Okay? One more time, please. नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः नमः शूराय चावविन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमो बिल्मिने च कवचिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमः श्रुताय च श्रुतसेनाय च नमः श्रुताय च श्रुतसेनाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावविन्दते च नमो वर्मिणे च वरूथिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो
वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च. Bit here and there, otherwise good. One more time. Slower children, it's good. Without mistake. नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्बाय च नमो जगन्याय च बुद्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः ऊर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः चाशुरताय च नमः शूराय चावबिन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च. We'll do one more, all three together. नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापगल्बाय च नमो जगन्याय च बुद्नियाय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः ऊर्वर्याय च कल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय चाशुरताय च नमः शूराय चावबिन्दते च नमो वर्मिणे च वरूतिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च.